नमस्ते क्रोध संस्थाय पिंगलाय नमोस्तुते पिंगलाय नमोस्तुते नमस्ते भद्ररूपाय नमस्ते भद्ररूपाय कृष्णाय च नमोस्तुते कृष्णाय च नमोस्तुते नमस्ते रौद्रदेहाय नमस्ते रौद्रदेहाय नमस्ते च अंतकाय च अंतकाय च नमस्ते च अंतकाय च नमस्ते च अंतकाय च नमस्ते यमसज्ञाय नमस्ते यमसंज्ञाय नमस्ते सौरये विभो नमस्ते सौरये विभो नमस्ते मंदसंज्ञाय नमस्ते मंदसंज्ञाय श्रीश्चराय नमोस्तुते श्रीश्चराय नमोस्तुते प्रसादं कुरु देवेश प्रसादं कुरु देवेश दीनस्य प्रणतस्य च दीनस्य प्रणतस्य च दीनस्य प्रणतस्य च दीनस्य प्रणतस्य च